शुद्धबालः सर्वशुद्धबालो मणिबालस्त आश्विनाः श्वेतः श्वेताक्षो ऋणतेर्द्राय पशुपदाय कर्णाजाम् अवलिप्ता रुद्रा नभोरूपाः पार्जन्याः शर्करो मधुस्नानम् मधुनकमुदो गदो मधुमत्पार्थिवगुं रजः मधुयोरसुनः पिता मधुमानो वनस्पतिर्मधुमां मधुसूर्यः माध्वरिगावो भवन्तु नः मधुस्नानं समर्पयामि मधुसलः सर्वशुद्धबालो मणिबालस्त आश्विनाः श्वेतः श्वेताक्षोरुणतिर्द्राय पशुपतये कर्णाजाम् अवलिप्ता रुद्रान् भवरूपाः पार्जन्य सूर्ये शान्तकुं समाहितम् अपागुं रसस्य जो रसस्तंभो गृहामुक्तं पुरासन्द्रायत्वा जुष्टं गृहं मेघते जो निरिन्द्रायत्वा जुष्टतमम् आश्विनाः श्वेतः श्वेताक्षो ऋणतिर्द्राय पशुपतये कर्णाजाम् अवलिप्ता रुद्रान् भवरूपाः पार्जन्याः